हरिः ओम्। अथ श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरार्धे षडशीतितमोऽध्यायः। राजोवाच ब्रह्मन् वेदितुमिच्छामः स्वसारं रामकृष्णयोः यथोपयेमे विजयो या ममासीत् पितामही। श्रीशुक उवाच अर्जुनस्तीर्थयात्रायां पर्यटन् नवनीं प्रभुः गतः प्रभासमशृणोन् मातुलेयीं स आत्मनः दुर्योधनाय रामस्तां दास्यतीति न चापरे तल्लिप्सुः स यतिर्भूत्वा त्रिदण्डी द्वारकामगात् तत्र वै वार्षिकान् मासान् अवात्सीत् सर्वसाधकाः पौरैः सभाजितो भीक्ष्णं रामेणाजानता च सः एकदा गृहमानीय आतिथ्येन निमन्त्रितम् श्रद्धयोपरुतं भैक्ष्यं बलेन बुभुजे किल सोपश्यत्तत्र महतीं कन्यां वीरमनोहरां प्रीत्युत्फुल्लेक्षणस्तस्यां भावक्षुब्धं मनो दधे सापितं चकमे वीक्ष्य नारीणां हृदयङ्गमम् हसन्ती व्रीडितापाङ्गी तन्यस्तहृदयेक्षणा तां परं समनुध्यायन् अन्तरं प्रेप्सुरर्जुनः न लेभे सम्भ्रमच्चित्तः कामेनातिबलीयसा महत्यां देवयात्रायां रथस्थां दुर्गनिर्गतां जहारानुमतः पित्रोः कृष्णस्य च महारथः रथस्थो धनुरादाय शरांश्चारुन्धतो भटान् विद्राव्यक्रोशतां स्वानां स्वभागं मृगराडिव तच्छ्रुत्वा क्षुभितो रामः पर्वणीव महार्णवः गृहीतपादः कृष्णेन सुहृद्भिश्चान्वशाम्यत प्राहिणोत्पारिबर्हाणि वरवध्वोर्मुदा बलः महाधनोपस्करेभ रथाश्व नरयोषिताः। श्रीशुक उवाच कृष्णस्यासीत् द्विजश्रेष्ठः श्रुतदेव इति श्रुतः कृष्णैकभक्त्या पूर्णार्थः शान्तः कविरलम्पटः स उवास विदेहेषु मिथिलायां गृहाश्रमी अनीहया गताहार्य निवर्तित निजक्रियः यात्रामात्रं त्वहरः दैवादुपनमत्युत नाधिकं तावता तुष्टः क्रियाश्चक्रे यथोचिताः तदा तद्राष्ट्रपालोऽङ्ग बहुलाश्व इति श्रुतः मैथिलो निरहमान उभावप्यच्युतप्रियौ तयोः प्रसन्नो भगवान् दारुकेणारुतं रथम् आरुह्य साकं मुनिभिर्विदेहान् प्रययौ प्रभुः नारदो वामदेवोत्रिः कृष्णो रामोऽसितोरुणिः अहं बृहस्पतिः कण्वो मैत्रेयश्च वनादयः तत्र तत्र तमायान्तं पौरा जानपदा नृप
उपतस्तु सार्ग्यहस्ता ग्रहे सूर्यमिवोदितम् आनर्तधन्व कुरुजाङ्गलकङ्कमस्य पाञ्चालकुन्तिमधुकेकयकोसलाणाः अन्ये च तन्मुखसरोज मुदारहास स्निग्धे क्षणं नृपपपुर्दृशिभिर्नृनार्यः तेभ्यस्ववीक्षणविनष्ट तमिस्रद्रुभ्यः क्षेमं त्रिलोकगुरुरर्थ दृशं च यच्छन् शृण्वन्ति गन्तधवलं स्वयशोषुभग्नम् गीतं सुरेन्द्रुपिरकाच्छनकैर्विदेहान् तेच्युतं प्राप्तमाकर्ण्य पौरा जानपदा नृप अभीयुर्मुदितास्तस्मै गृहीतार्हणपाणयः दृष्ट्वा त उत्तमश्लोकं प्रीत्युत्फुल्लाननाशयाः कैर्धृताञ्जलिभिर्नेमुः श्रुतपूर्वांस्तथा मुनीन् स्वानुग्रहाय सम्प्राप्तं मन्वानौ तं जगद्गुरुं मैथिलश्रुतदेवश्च पादयोः पेततु प्रभोः न्यमन्त्रयेतां दासार्हम् आतिथ्येन सह द्विजैः मैथिलश्रुतदेवश्च युगपत्संहताञ्जलि भगवांस्तदभिप्रेत्य द्वयोः प्रियचिकीर्षया उभयोराविशद्गेहम् उभाभ्यां तदलक्षितः श्रोतुमप्यसतां दूरान् जनकः स्वगृहागतान् अनितेष्वासनाग्रेषु सुखासीनान् महामनाः प्रवृद्धभक्त्या उद्धर्ष हृदयास्रा विलेक्षणः नत्वा तदङ्घ्रिन् प्रक्षाल्य तदपो लोकपावनीः सकुटुम्बो वहन्मूर्ध्ना पूजयाञ्चक्र ईश्वरान् गन्धमाल्याम्बराकल्प धूपदीपार्घ्यगोवृषैः वाचा मधुरया प्रीणन्निदमाहान्नतर्पितान् पादावङ्कगतौ विष्णोः संस्पृशन् शनकैर्मुदा राजोवाच भवान् हि सर्वभूतानाम् आत्मा साक्षी स्वदृग्विभो अथनस्त्वत्पदाम्भोजं स्मरतां दर्शनं गतः स्ववचस्तद्रुतं कर्तुम् अस्मदृग्गोचरो भवान् यदात्थैकान्तभक्तान्मे नानन्तः श्रीरजप्रियः को नु त्वच्चरणाम्भोजमेवं विद्विसृजेत् पुमान् निष्किञ्चनानां शान्तानां मुनीनां यस्त्वमात्मदः योऽवतीर्ये यतोर्वंशे नृणां संसरतामिह यशो वितेने तच्छान्त्यै त्रैलोक्यवृजिनापहम् नमस्तुभ्यं भगवते कृष्णाय कुण्ठमेधसे नारायणाय ऋषे सुशान्तं तपईयुषे दिनानि कतिचित् भूमन् गृहान्नो निवसद्विजैः समेतः पादरजसा पुनीहीदं निमेः कुलम् इत्युपमन्त्रितो राज्ञा भगवान् लोकभावनः उवास कुर्वन् कल्याणं मिथिला नरयोषिताम् सुतदेवोच्युतं प्राप्तं स्वगृहान् जनको यथा नत्वा मुनिन् सुसंवृष्टो धुन्वन् वासो ननर्तः
तृणपीठभृशि श्वेतानानीतेष्वुपवेश्य सः स्वागतेनाभिनन्द्याङ्घ्रीन् सभार्यो वनिजे मुदा तदम्बसा महाभाग आत्मानं सगृहान् वयम् स्नापयाञ्चक्र उद्धर्षो लब्ध सर्व मनोरथा फलार्हणो क्षीरशिवामृताम्बुभिर्मृदा सुरभ्या तुलसी कुशाम्बुजैः आराधयामास यथोपपन्नया सपर्यया सत्त्वविवर्धनान्धसा सतर्कयामास कुतो ममन्वभूत् गृहान्धकूपे पतितस्य सङ्गमः यः सर्वतीर्थास्पदपादरेणुभिः कृष्णेन चास्यात्मनिकेतभूसुरैः सूपविष्टान् कृतातिथ्यान् श्रुतदेव उपस्थितः सभार्य स्वजनापत्य उवाचाङ्ग्र्यभिमर्शनः श्रुतदेव उवाच नाद्यनो दर्शनं प्राप्तः परं परमपूरुषः यर्हीदं शक्तिभिः सृष्ट्वा प्रविष्टो ह्यात्मसत्तया यथा शयानः पुरुषो मनसैवात्ममायया सृष्ट्वा लोकं परं स्वाप्नम् अनुविश्यावभासते शृण्वतां गदतां शश्वत् अर्चतां त्वाभिवन्दतां नृणां संवदतामन्तर्हृदि भास्यमलात्मनां हृदिस्थोऽप्यतिदूरस्थः कर्म विक्षिप्तचेतसाम् आत्मशक्तिभिरग्राह्योऽप्यन्त्युपेत गुणात्मनाम् नमोऽस्तु तेऽध्यात्मविदां परात्मने अनात्मने स्वात्मविभक्तमृत्यवे सकारणाकारणलिङ्गमीयुषे स्वमायया संवृतरुद्धदृष्टे सत्वं शादि स्वभृत्यान्नः किं देव करवामहे एतदन्तो नृणां क्लेशो यद्भवानक्षिगोचरः श्रीशुक उवाच तदुक्तमित्युपाकर्ण्य भगवान् प्रणतार्तिः गृहीत्वा पाणिना पाणिन् प्रहसन्स्तमुवाचः श्रीभगवानुवाच ब्रह्मन्स्तेऽनुग्रहार्थाय सम्प्राप्तान् विद्यमोन्मुनीन् सञ्चरन्ति मया लोकान् पुनन्तः पादरेणुभिः देवाक्षेत्राणि तीर्थानि दर्शनस्पर्शनार्चनैः शनैः पुनन्ति कालेन तदप्यर्हत्तमेक्षया ब्राह्मणो जन्मना श्रेयान् सर्वेषां प्राणिनामिह तपसा विद्यया तुष्ट्या किमु मत्कलया युतः न ब्राह्मणान्मे दयितं रूपमेतच्चतुर्भुजं सर्वदेवमयो विप्रः सर्वदेवमयो ह्यहम् दुष्प्रज्ञा अविदित्वैवम् अवजानन्त्यसूयवः गुरुं मां विप्रमात्मानम् अर्चादा विद्यदृष्टयः चराचरमिदं विश्वं भावाये चास्य हेतवः मद्रूपाणीति चेतस्या धत्ते विप्रो मदीक्षया तस्मात् ब्रह्मन् ऋषीनेतान् ब्रह्मन्मच्छ्रद्धयार्चय एवं चेदर्चितोऽस्म्यद्धा नान्यथा भूरिभूतिभिः श्रीशुक उवाच सैत्थं प्रभुनादिष्टः सह कृष्णान् द्विजोत्तमान् आराध्यैकात्मभावेन
मैथिलश्चापसद्गतिम् एवं स्वभक्तयो राजन् भगवान् भक्तभक्तिमान् उषित्वादिश्य सन्मार्गं पुनर्द्वारवतीमगात्। हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे श्रुतदेवानुग्रहो नाम षडशीतितमोऽध्यायः। श्रीकृष्णार्पणमस्तु।